अस्तु आरम्भं करोतु। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणवाक्यकारं पतन् पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सूत्रमस्ति तत्र रक्ते इति सूत्रं वयं दृष्टवन्तः इति मन्ये। तत्र पूर्वोक्तनियमानुसारं लाक्षादिना रक्ते यः लोहितशब्दः तस्मात् कन् स्यात् लिङ्गबाधनं वा इत्येव। तत्रापि एवमस्ति, नीप् प्रत्ययः भवति, नीप् प्रत्यय उत्तरं कन् प्रत्ययः भवति इति एकं रूपं भवति। तत् अपरं रूपमस्ति ङी प्रत्ययं बाधित्वा तत्र कन् प्रत्ययः भवति इति अपरं रूपमस्ति। यदि ङी प्रत्ययपक्षे तु लोहिनिका इति रूपं भवति, लोहिनी इति भवति तत्र वर्णात्तोपदात्तो नः इति सूत्रेण तत्र ङीप् प्रत्ययः अनन्तरं सूत्रसङ्ख्या अस्ति तदनन्तरं तत्र यदि कन् प्रत्ययः अनन्तरं लोहिनी इति शब्दात् पुनः कन् प्रत्ययः भवति चेत् तत्र किं भवति, लोहिनिका इति केणः इति सूत्रेण तत्र ह्रस्वः भवति, लोहिनिका इति रूपं भवति नीप प्रत्ययपक्षे। अन्यपक्षे तु लोहितिका इति रूपं भवति। लोहितशब्दः नीपागमनात् पूर्वमेव, नी प्रत्ययात् पूर्वमेव तत्र किं भवति, कन् प्रत्ययः भवति। कन् प्रत्ययः भवति चेत् लोहित क तत्र प्रत्ययस्तात् कात् पूर्वस्य इतोप्यसुपः इति तत्र इकारः, तर्हि लोहितिका इति तत्र रूपं भवति, टाप् प्रत्ययः भवति। तत्र एवं रूपद्वयं भवति लिङ्गबाधनं वा इति वार्तिकेन। तावत्पर्यन्तं वयं ह्यः उक्तवन्तः लोहितिका, लोहिनिका, शाटी इत्यर्थे। इदानीं रक्तस्य स्थाने कालाच्च इति तदपि सूत्रमस्ति। कालात् च, काल इति शब्दः तत्र अनित्यवर्णे रक्ते च वर्तमानात् स्वार्थे कन् इति तत्र कालाच्च इति तत्र तत्र अनुवृत्तिं पश्यामः वयं किं किम् अस्ति इति। रक्ते इति अनुवर्तते, कन् इति अनुवर्तते, अनन्तरं स्वार्थे इति, स्वार्थे एव अयं नियमः स्वार्थे भवति। तर्हि तत्र एवमस्ति, पूर्वोक्तविषयाः सर्वे अत्रापि भवन्ति, तदेव तत्र दत्तं। वर्णे च नित्ये इत्यपि अनुवर्तते, अत्र रक्ते इत्यपि अनुवर्तते इति द्वयम् अनुवर्तते इति तत्र अस्ति। वर्णे च अनित्ये पुनः रक्ते इति द्वयम् अनुवर्तते। तर्हि सूत्रस्य अर्थः भवति अनित्ये वर्णे रक्ते च वर्तमानात् स्वार्थे कन् इति फलितम् इति। कालात्, काल इति शब्दात् कालवर्णः अस्ति खलु, कृष्णवर्णः काल इति। तर्हि कालात् अनित्ये वर्णे रक्ते च वर्णार्थे रक्तार्थे च वर्तमानात् स्वार्थे कन् इति फलितम्। स्वार्थे तत्र कन् प्रत्ययः भवति इत्यर्थः। अनित्यवर्ण तथा रक्ते इत्यर्थे वर्तमानात् कालशब्दात् कन् प्रत्ययः स्यात् इत्यर्थः। पूर्वोक्तनियमः रक्त इत्यस्य स्थाने तत्र किमस्ति, लोहितवर्णः आसीत्, तत्र भिन्नवर्णः आसीत्। अत्र तु एवं एतस्य काल इति अस्ति। तत्र कालः इति तत्र प्रथमं तु तत्र कस्य उदाहरणम्, अनित्यवर्णे इत्यस्य उदाहरणं। प्रथमम् उदाहरणम् अनित्यवर्णे, यदा सर्वदा न भवति तद्, यदा वयं तदा वयं दृष्टवन्तः, कोपेन
कोपेन कस्यापि मुखं लोहितवर्णं भवति तर्हि तद् अनित्यवर्णः इति अस्ति। परन्तु यदा वस्त्रेषु वा अन्यत्र भवति वर्णः तद् यस्य उत्पत्तेः आरभ्य समाप्तिपर्यन्तं तस्य नाशपर्यन्तं सः वर्णः भवति इति कृत्वा सः वर्णः नित्यवर्णः इति उच्यते। यदा कोपप्रभवादि वर्णाः मुखे वा तत्सर्वं वस्तुतः अनित्यवर्णाः इति उच्यन्ते। तर्हि तस्य अनित्यवर्णस्य उदाहरणमस्ति कालकं मुखम् इति उदाहरणं। कालकं मुखं वैलक्ष्येण कालकं मुखं वैलक्ष्येण इति तत्र किञ्चित् लज्जया किञ्चित् मुखं कृष्णवर्णः जातः इति अर्थे कालकं मुखं वैलक्ष्येण इति तत्र अस्ति प्रयोगः। कालः एव कालकम् इति, कालः एव कालकं, तत्र स्वार्थे अस्ति कन् प्रत्ययः, काल एव कालकम्। प्रक्रियाविषयः तु चिन्तनीयः नास्ति। भवन्तः जानन्ति कालवर्णात् काल इति शब्दात् कन् प्रत्ययः भवति चेत् नपुंसकलिङ्गे कालकम् इति रूपं भवति। पुनः रङ्गः हुआ रञ्जितम् इति न इति रक्तार्थे कालकः पटः इति, कृष्णवर्ण वस्त्रम् इत्यर्थे कालकः पटः। उदाहरणद्वयं दत्तं। पुल्लिङ्गे तु कालकः पटः इति दत्तः, स्त्रीलिङ्गे तु कालिका शाटी इति तत्र अस्ति, शाटिका, कालिका शाटी इति उक्तं। कालिका शाटी इत्युक्ते कृष्णवर्णस्य शाटिका इत्यर्थः। एवं तत्र सर्वं स्पष्टमस्ति इति कृत्वा तत्र प्रत्ययः कन् प्रत्ययः भवति, कन् प्रत्ययः भूत्वा तत्र एवं रूपाणि भवन्ति। अस्तु, तदनन्तरम् अग्रिमं सूत्रमस्ति विनयादिभ्यष्ठक् इति अग्रिमं सूत्रं। विनयादिगणः, विनयादिगणपठितशब्देभ्यः इत्यर्थः। विनयादिगणपठितशब्देभ्यः किं भवति? तत्र ठक् प्रत्ययः भवति स्वार्थे। विनयादिगणः तत्र अस्ति पुस्तके भवतां। विनयादिगणे विनय, समय, उपाय इत्यादि शब्दाः तत्र भवन्ति। अकस्मात्, समाचार, उपचार, व्यवहार, संप्रदान, समुत्कर्ष, समूह इत्यादि शब्दाः तत्र किं भवति? विनयादिगणे गणान्तर्गतशब्दाः। येभ्यः शब्देभ्यः किं भवति? एतेभ्यः शब्देभ्यः कस्मिन् अर्थे? स्वार्थे। स्वार्थे किं भवति? एभ्यः शब्देभ्यः स्वार्थे कः प्रत्ययः भवति? कन् प्रत्ययः, ठक् प्रत्ययः भवति। कन् प्रत्ययस्य स्थाने विनयादि प्रातिपदिकेभ्यः स्वार्थे ठक् प्रत्ययः भवति इत्यर्थः। तत्र उदाहरणमस्ति वैनयिकः, सामयिकः इति उदाहरणद्वयं तत्र दत्तमस्ति। विनय एव वैनयिकः इति अस्ति, समय एव सामयिकः इति अस्ति। विनयः एव वैनयिकः, अर्थात् अर्थे कोऽपि भेदः नास्ति। स्वार्थे कप्रत्ययः भवति। समयः एव सामयिकः, तत्रापि एवमेवं भवति। तत्र विनयशब्दात् ठक् प्रत्ययः भवति। विनयशब्दात् ठक् प्रत्ययः भवति चेत् विनयिक इति भवति। ठक् प्रत्ययस्य स्थाने ठकार ठ इत्यस्य इकादेशः भवति। विनयिक, तदनन्तरम् आदिवृद्धि वैनयिक, यस्य इति चैत्याकारलोपः वैनयिक इति भवति। सामयिकः इति तत्र रूपं भवति। सामयिकः इति समयशब्दात् एवमेवं सामयिकः। उपाय इति शब्दः अस्ति। उपाय इति शब्दात् ठक् प्रत्ययः तु भवत्येव, गणसूत्रमस्ति। तत्र उपाय इत्यत्र ह्रस्वत्वं भवति। ह्रस्वः कस्य भवति? उपाय इत्यत्र एकैव दीर्घस्वरः अस्ति, पकार उत्तर आकारः। तर्हि पकार उत्तर आकारस्य ह्रस्वः भवति। तर्हि उपाय शब्दात् ठक्, उपाय ठक् भवति चेत् उपाय इक इति भवति। उपाय इक इति भवति। आदिवृद्धि भवति, औपाय इक इति भवति। गणसूत्राधारेण
उपाय इत्यत्र पकार उत्तर आकारस्य ह्रस्वः भवति तर्हि किं भवति औपयिक इति भवति औपयिक यस्य इति चैत्य कारलोपे औपयिक इति रूपं भवति पकार उत्तर आकारस्य ह्रस्वम् अत्र अधिकमस्ति तद्गणसूत्राधारेण उपायात् ह्रस्वत्वं च इति उपायात् ह्रस्वत्वं च तर्हि तत्र एतदभूत् तदनन्तरं वाचो व्याहृतार्थायाम् इति अस्ति यत्र सन्देहः भवति सन्देहार्थः भवति वाचो व्याहृतार्थायाम् इति अग्रिमं सूत्रम् संदिष्टार्थायाम् इति अस्ति अर्थायां वाचि विद्यमानात् वाक् शब्दात् स्वार्थे तत्र किं भवति ठक् च स्यात् इति उक्तम् संदिष्टार्थया संदिष्टार्थः यत्र भवति व्याहृतार्थवाणी इति भवति तत् व्याहृतार्थवाणी इत्यस्य तत्र उक्तं यत्र संदिष्टार्थः संदेशवाग्वाचिकं स्यात् इति संदिष्टार्थः नाम अहं पश्यामि संदेशरूपेण संदेहार्थकं नास्ति एतत् संदिष्टार्थं नाम यत्र संदेशरूपेण या वाक् भवति यदा संदेशवाक् वाचिकं स्यात् इति अस्ति संदेशवाक् वाचिकं स्यात् इति संदेशवाक् अस्ति वाचिकमिति संदेशवाक्यमस्ति संदेशवाक्यं संदिष्टार्थायां वाचि विद्यमानात् वाक् शब्दात् अर्थात् कश्चन दूतः कुत्रापि गच्छति सः कमपि सन्देशम् आनयति तं सन्देशं सः वदति तर्हि तद् वाचिकम् इति तत्र प्रयोगः सन्देशवाक् वाचिकम् इति संदिष्टार्थवचनम् इत्यर्थः संदिष्टार्थायां वाचि संदिष्टार्थे अभिधेये संदिष्टार्थया तत्र मनोरमायाम् अस्ति संदिष्टार्थया दूतवाचा इति एकनिमेषः मम किञ्चित् इतस्ततः गतम् वाचो व्याहृत एतदपि तदेव अस्ति अर्थात् संदिष्टार्थ वाणी यत्र भवति तत्र अर्थात् सन्देशः एव यदा कोऽपि एकः एकं सन्देशं ददाति तं सन्देशं स्वीकृत्य सः अपरत्र गत्वा वदति तर्हि तस्मिन् अर्थे तत्र वाचिकम् इति शब्दः वाचिकम् इति तस्य उदाहरणम् अस्ति वाचिकम् इति तस्य उदाहरणं तत्र वाचिकम् इति तत्र उदाहरणं तु अग्रिमसूत्रे तत्र दृश्यते अनन्तरं अग्रिमसूत्रे दृश्यते वाचिकं श्रुत्वा क्रियमाणं कर्म इत्यर्थः वाचिकं श्रुत्वा क्रियमाणं कर्म इत्यर्थः इति कर्मेव कार्मणम् इति कार्मणं शब्दः अपि अस्ति तत्र एतस्य उदाहरणं वाचिकम् इति अस्ति भो एतस्य उदाहरणम् एतस्य सूत्रस्य उदाहरणम् अस्ति वाचिकम् वाच वाकेव अस्ति वाकेव वाचिकम् भिन्न वाचिक शब्दः अन्येपि प्रयोगे यदा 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 तत्र चतुर्विधा भिन्नयेपि वाचिकमस्ति तदपि भिन्नमस्ति यदा तत्रापि अस्ति आङ्गिकं वाचिकम् इत्यादिकम् अस्ति अत्र एषः अर्थः वाचिकम् वाच इति शब्दात् ठक् प्रातिपदिकात् ठक् भवति वाचि इति प्रातिपदिका ठक् भूत्वा वाचिकम् इति रूपं भवति रूपं तत्र सूत्रे तु तद् वाचिकम् इति तत्र दत्तं नास्ति कारण अग्रिमसूत्रे वाचिकम् उदाहरणे वाचिकम् इति आगतम् अस्ति वाचिकमपि अस्ति कर्मणमपि अस्ति अस्तु तर्हि वाच वाच ठक् इक वाचिक स्पष्टमस्ति तत्र अग्रे गच्छामः तद्युक्तात् कर्मणो अण्ण इति तद्युक्तात् कर्मणो अण्ण तद्युक्तात् तद्युक्तात् इत्युक्ते पूर्वस्य व्याहृतार्थायाम् इत्यस्य निर्देशः अस्ति अत्र
व्याहृतार्थायाम् अर्थात् तद्युक्त अर्थात् सन्दिष्टार्थयुक्त इत्यर्थः व्याहृतार्थायाम् इति अत्र अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् इत्यादिकं यथा पूर्वं भवति तद्युक्तात् कर्मणो अण् तद्युक्तात् कर्मणः अण् इति त्रिपदं सूत्रं तर्हि पूर्वोक्त प्रकाशित वाक् अस्ति खलु तदेव अस्ति कर्मेव कर्मणम् इति पूर्वोक्त संदेशवाचिकम् अर्थात् संदिष्टार्थ वाचिकं तेन युक्त तदनुसारं यत् कार्यं करोति तस्मात् तादृश कर्म यत्र भवति अर्थात् संदिष्टार्थः भवति संदेशं श्रुत्वा यत् कर्म करोति तादृश कर्म शब्दात् कर्म इति प्रातिपदिकात् किं भवति अण् प्रत्ययः भवति इति अर्थे यदा पश्यतु वाचिकं श्रुत्वा कर्मणं तर्हि तस्य आशयः केनचित् दूतेन कोऽपि सन्देशः आनीतः तत् श्रुत्वा तदनुसारं यत् कर्म करोति इत्यर्थः यत् कर्म करोति तत् किं कर्मणम् इत्युक्ते क्लियर् अस्ति वाचिकं श्रुत्वा यत् कर्म करोति तत् कर्मणम् इत्यर्थः तदेव तत्र वाचिकं श्रुत्वा क्रियमाणं कर्म इत्यर्थः वाचिकं श्रुत्वा क्रियमाणं कर्म इत्यर्थः कर्मणं कर्मैव कर्मणं भेदः नास्ति कर्म एव कर्मणं भवति अन्यत् तत्र भिन्नं किमपि नास्ति कर्मैव कर्मणं कर्मैव कर्मणम् इति उक्तं तर्हि कर्मशब्दः कर्मन् इति मूलशब्दः प्रातिपदिकं कर्मन् कर्मन् इत्यस्मात् अण् प्रत्ययः भवति आदिवृद्धि टिलोपः कर्म इति भवति अण् क्षम्यतां तत्र टिलोपः न भवति खलु अन् इति सूत्रेण प्रकृतिभावः भवति अन् इति सूत्रेण प्रकृतिभावः भवति प्रकृतिभावः भवति चेत् अन् इति प्रकृतिभावात् न टिलोपः इति अस्ति प्रकृतिभावः अन् इति प्रकृतिभावात् टिलोपः इति अस्ति दूतवाक्यं श्रुत्वा तथैव यत् क्रियते कर्म तत् कर्मणम् उच्यते इति तत्र अस्ति तत्र एतदेव तस्य विवरणं दत्तमस्ति दूतवाक्यं श्रुत्वा तथैव यत् क्रियते तत् कर्मणम् इति उच्यते तदेव वाचिकं श्रुत्वा इति वाचिकं श्रुत्वा इत्यर्थः अस्तु तावदेव तत्र विवरणं करणीयमस्ति अग्रिमं सूत्रम् ओषधेरजातौ इति अग्रिमं सूत्रम् ओषधेरजातौ ओषधेः अजातौ इति द्विपदं सूत्रम् अण् अनुवर्तते यदा जाति अर्थः न भवति चेत् तदेव अजातौ इति उक्तम् जात्यर्थः न भवति चेत् तत्र जात्यर्थः यदि नास्ति तर्हि तस्मात् किं भवति स्वार्थे औषध इति शब्दात् अण् प्रत्ययः भवति
अजात्यर्थे इति अर्थः। अजात्यर्थे जात्यर्थरहिते जात्यर्थः यत्र वर्तमानः न भवति तदा औषधिशब्दात् स्वार्थे अण् प्रत्ययः भवति इत्यर्थः। अण् प्रत्ययः भवति। औषधि इति शब्दात् अण् प्रत्ययः भवति स्वार्थे। जात्यर्थ अत्र यदा उदाहरणं तत्र औषधं पिबति, औषधं पिबति तत्र किमस्ति, एकः जाति नास्ति, तत्र एकस्य औषधस्य ग्रहणं करोति तावदेव अर्थः अस्ति, जाति नास्ति। परन्तु यदा यदा वयं वदामः औषधयः इति प्रयोगः भवति, औषधयः औषधि औषधयः औषधयः तत्तु जातिः अस्ति, अर्थात् तत्र सर्व औषधीनाम् अन्तर्भावः अस्ति औषधयः इति। परन्तु यदा भवन्तः औषधं पिबति इति वदति तत्र सर्वेषाम् औषधानाम् अन्तर्भावः न भवति, कस्यचित् विशिष्टस्य औषधस्य योगः अस्ति, प्रयोगः अस्ति। यदा वयं वदामः न, यदा वयं खादामः मेडिसिन् स्वीकरोमि इति वयं वदामः, तर्हि मेडिसिन् स्वीकरोमि इति मेडिकल् शाप् मध्ये ये ये औषधाः सन्ति तानि सर्वाणि स्वीकरोति इत्यर्थः नास्ति। तस्मिन् समये वैद्येन यद् निर्दिष्टम् औषधं स्वीकरोति इत्यर्थः। परन्तु तत्र अन्यत्र तु आपणे तु मेडिसिन्स् इत्युक्ते सर्वविध औषधाः भवन्ति इत्यर्थः। तत्र जाति, मेडिकल् शाप् इत्यत्र जाति, मेडिसिन् स्वीकरोति इत्यत्र व्यक्ति इति भेदः अस्ति। औषधं पिबति इत्यत्र औषधं पिबति इत्यत्र व्यक्ति अस्ति, जाति नास्ति, कस्यचित् विशिष्टम् औषधं स्वीकरोति इत्यर्थः। परन्तु पश्यतु, औषधयः क्षेत्रे रूढाः, तत्र पश्यतु औषधयः इति शब्दः क्षेत्रे रूढाः, तत्र क्षेत्रे औषधयः भवन्ति, तत्र रूढशब्दः अस्ति सः, तत्र औषधि तत्र इदानीं रूढाः इति तत्र औषधयः क्षेत्रे आरूढाः अर्थात् स्थापिताः सन्ति, वर्धिताः सन्ति इत्यर्थः, स्थापिताः सन्ति इति अर्थः। तत्र औषधयः इत्यस्य एकः विशिष्ट अर्थः नास्ति, तत्र औषधयः इति जातिः अस्ति, तस्मात् तत्र अण् न भवति, तत्र औषधयः इति भवति। यदा वयं स्वीकुर्मः औषधं तदा औषधम् इति वदामः इति भेदः। औषधि औषधम् एतयोः मध्ये एषः भेदः। औषधि इति जातिवाचकः शब्दः, औषधम् इति व्यक्ति यत् स्पेशल् यत् स्वीकरोति तत्। औषधि इति शब्दः, औषधिः एव औषधम्, औषधि शब्दः अतिवृद्धि अन्तिमवर्णलोपः, औषध औषध सुप्रत्यये अमादेशे पूर्वरूपे औषधम् इति। अग्रिमं सूत्रं प्रज्ञादिभ्यश्च इति अग्रिमं सूत्रम्। प्रज्ञादिभ्यश्च गणः अस्ति, प्रज्ञादिगणः। प्रज्ञादिगणे प्रज्ञा, वणिज, उषिज, उष्णिज, प्रत्यक्ष, विद्वस, वेदन, षोडन, विद्या, मनस इत्यादि इत्यादि के बहवः शब्दाः सन्ति। ते सर्वे शब्दाः तत्र अन्तर्भूताः सन्ति तस्मिन् गणे। प्रज्ञादिगणे एते सर्वे शब्दाः अन्तर्भूताः सन्ति। तर्हि यदा प्रज्ञयेव प्राज्ञः, प्रज्ञ तर्हि तस्मिन् गणे ये शब्दाः भवन्ति तेभ्यः शब्देभ्यः किं भवति, तेभ्यः शब्देभ्यः अण् प्रत्ययः भवति। अण् प्रत्ययः अत्र अनुवर्तते, स्वार्थे अण् भवति, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः पाश्चात्। प्रज्ञयेव प्राज्ञः, प्रज्ञयेव प्राज्ञः, तत्र तस्य उदाहरणमस्ति
प्राज्ञः इति उदाहरणं। प्रज्ञशब्दात् बुद्धिमान्, प्रज्ञः इत्युक्ते बुद्धिमान् इत्यर्थः, प्राज्ञः इत्यपि बुद्धिमान् इत्यर्थः। प्राज्ञः एव प्रज्ञः एव प्राज्ञः। प्रज्ञा अण्ण आदिवृद्धि एतत् सर्वं पूर्वोक्तप्रकारेण तत्र विशेषतया किमपि वक्तव्यं नास्ति। प्रज्ञा अण्ण भवति, आदिवृद्धिः भवति, यस्यति चेति अकारलोपः भवति, सुप्रत्यय प्राज्ञः। स्त्रीलिङ्गे तु प्राज्ञी इति भवति, स्त्रीलिङ्गे तु प्राज्ञी ठिट्ठाणञ्य इति भवति। स्वयं ज्ञात्री इत्यर्थः। प्रज्ञा एव प्राज्ञी, प्रज्ञा इति भवति प्रज्ञशब्दस्य बुद्धिमान् इत्यस्य स्त्रीलिङ्गे, प्रज्ञ इत्यस्य स्त्रीलिङ्गशब्दः किं भवति? प्रज्ञा इति भवति, प्रज्ञा इति भवति। तस्मिन् अर्थे प्राज्ञी इति शब्दः इत्युक्ते बुद्धिमती इत्यर्थः। प्रज्ञा इत्युक्ते बुद्धिमती इत्यर्थः। अस्तु, दैवतः, देवता एव दैवतः। दैवतः देवता एव तत्र अस्ति। सत्यं परं दैवतम्। देवशब्दः, देवताशब्दः, देवताशब्दात् अण् प्रत्ययः पूर्वोक्तप्रकारेण अन्तिमवर्णलोपः इत्यादिकं भवति, आदिवृद्धि दैवतः इति। बन्धुः एव बान्धवः। बान्धवः नाम बन्धुः एव बान्धवः। बन्धुः एव, बन्धुः इत्युक्ते कोऽपि वा तत्र बान्धव, रिलेटिव्स् इत्यर्थे। मराठी भाषायां बन्धु इति भ्राता इत्यर्थे प्रयुज्यते। अस्तु, चिन्ता तदपि अस्ति, बन्धुः एव इति। बन्धु अण् इति अस्ति, तत्र आदिवृद्धि भो भवति, तत्र नै बन्धु इति तत्र बन्धु इति सत्यं बन्धु इति आदिवृद्धि भवति। बन्धु उकारस्य स्थाने ओकारः गुणः भवति, और गुणः इति एवं सर्वं बन्धु बान्धु अवादेशः बान्धवः इति। अस्तु, तावदेव। मृतस्तिकन् इति अग्रिमं सूत्रम्। मृतस्तिकन्, मृतः मृदः तिकन् इति पदच्छेदः। मृत्तिका इति शब्दः अस्ति। मृत्तिका, मृत्तिका इति शब्दस्य व्युत्पत्तिं दर्शयन्ति। मृदेव मृत्तिका, मृतस्ति मृदेव मृत्तिका अस्ति, भेदः नास्ति। मृत इति प्रातिपदिकात् मृदशब्दात् मृत्शब्दात् स्वार्थे तिकन् प्रत्ययः स्यात् इत्यर्थः। मृत्शब्दात् स्वार्थे, मृत्शब्दात् स्वार्थे तिकन् प्रत्ययः। मृत्शब्दात् तिकन् प्रत्ययः। मृत्शब्दः, मृत्शब्दात् तिकन् प्रत्ययः भवति। तिकन् प्रत्यय मध्ये, तिकन् प्रत्ययः इत्युक्ते तिक इति अवशिष्यते, तिक इति अवशिष्यते। मृत् तिक, मूलशब्दः मृद् अस्ति, दकारः, तिक भवति। तत्र दकारस्य चर्त्वेन तकारः भवति, दकारस्य चर्त्वेन तकारः भवति, खरि च। तर्हि मृत् तिक, मृत्तिका। स्त्रीलिङ्गे टापु प्रत्ययः मृत्तिका इति भवति। स्त्रीलिङ्गे टापु प्रत्ययः मृत्तिका।
अस्तु तत्र पुनः अग्रिमं सूत्रं सस्नौ प्रशंसायाम् इति अग्रिमं सूत्रम्। सस्नौ प्रशंसायाम् प्रशंसार्थे रूपप्रत्ययः आगतः इति पूर्वं तस्य अपवादः एषः। सस्नौ प्रशंसायां मृदः इति अनुवर्तते, स्वार्थे इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् इति सर्वं यथा पूर्वं भवति। मृदः प्रशंसा विशिष्टे अर्थे वर्तमानात् मृत् शब्दात् स इति प्रत्ययः भवति, स्न इति प्रत्ययः अपि भवति। प्रत्ययद्वयं प्रशस्तामृत् इति अस्ति। प्रशस्तामृत् यत्र प्राशस्त्यं दर्शयति, प्रशंसां दर्शयति, वैशिष्ट्यं दर्शयति, तादृशे सन्दर्भे प्रशस्तामृत् इत्यर्थे मृत् शब्दात् स प्रत्ययः भवति चेत् मृत् स, मृद् मृद् स चर्त्वं मृत् स मृत्स इति भवति। मृत्स इति भवति। मृत्स इति भवति टाप् भूत्वा मृत्सा इति रूपं भवति। मृत्सा इति रूपं भवति टाप् प्रत्ययः स प्रत्ययः। स्न प्रत्ययः भवति चेत् मृद् स्न चर्त्वं मृत् स्न मृत्स्न इति भवति। मृत्स्न टाप् प्रत्ययः भवति। मृदेव अस्ति, मृदेव मृत्स्न, मृदेव मृत्सा, किञ्चित् प्रशस्तार्थं प्राशस्त्यम् अत्र अस्ति। अग्रिमसूत्रे उत्तरसूत्रे अन्यतरस्यां ग्रहणात् नित्यम् अयं नित्यमिदं नित्योऽयं नियमः। किमस्ति? अग्रिमसूत्रे अन्यतरस्याम् इति शब्दस्य प्रयोगः कृतः। तेन कारणेन अत्र किं ज्ञातव्यम्? एतस्य अन्यथा तु इतः अनुवृत्ति कर्तुं शक्यमासीत्। एतस्य नित्यत्वम् अनित्यत्वम् इति विषयः नास्ति, अग्रे गच्छति स्म। तर्हि अन्यतरस्यां ग्रहणेन अत्र नित्यमिति अवगन्तव्यम् इत्यर्थः। एतत् सूत्रद्वयमपि नित्यं विधीयते इति। केषाञ्चन आचार्याणां मते तु एतत् ज्ञातयः प्राग्गुणः इत्यादि परिगणितेषु अनयोः प्रत्ययोः अन्तर्भावात् अनित्यत्वमेव अनयोः उचितम् इत्याहुः इति मनोरमाकारः। मनोरमा पश्यतु, केषाञ्चन एतद् सिद्धान्तकौमुदीकारः वदति उत्तरसूत्रे अन्यतरस्यां ग्रहणात् नित्यमस्ति इति वदति। अत्र महाविकल्पः अत्र न बाधते, अत्र विषयः नास्ति, वा इति अत्र न भवति इति। परन्तु वस्तुतस्तु किं भवति? पश्यतु, बालं मनोरमाकारः वदति वस्तुतस्तु ज्ञादयः प्राग्गुणः इत्यादि परिगणितेषु तत्र केषाञ्चन तत्र धातूनां वयं केषाञ्चन प्रत्ययानां विषये तत्र पूर्वं दृष्टवन्तः। ज्ञादयः प्राग्गुणः इत्यादि परिगणितेषु अनयोः प्रत्ययोः अनन्तर्भावात् अनित्यत्वम् एव अनयोः उचितम् इत्याह वयं पठितवन्तः पूर्वं। केषाञ्चन स्वार्थिकप्रत्ययाः महाविभाषा अस्ति, वा अस्ति सर्वत्र विकल्पेन भवति चेदपि तत्र केषाञ्चन प्रत्ययानां विषये वयं गतसूत्रेषु दृष्टवन्तः। कुत्र अहम् उक्तवान्? तत्र इतः आरभ्य एतावत् पर्यन्तम्, इतः आरभ्य एतावत् पर्यन्तम्, इतः आरभ्य एतावत् पर्यन्तम् इति द्वित्रि तत्र उक्तं। तत्र एका गणे कुत्रापि वा भवतु, यथा ज्ञातयः प्राग्गुणः इत्यादि परिगणितेषु अनयोः प्रत्ययोः अनन्तर्भावात्, अर्थात् एतयोः प्रत्ययोः तत्र अन्तर्भावः नास्ति। एतयोः प्रत्ययोः अन्तर्भावः नास्ति इति कृत्वा तत्र किमस्ति? तत्र एतत् वस्तुतः अनित्यं
एतस्य अनित्यत्वमेव उचितम् इति मनोरमाकारः। तो सिद्धान्तकौमुदीकारस्य पक्षे एतौ प्रत्ययौ नित्यौ, मनोरमाकारस्य पक्षे तु अनित्यौ इति अस्ति। अग्रिमं सूत्रं किमस्ति? बहुअल्पर्थात् चस्कारकाद् अन्यतरस्याम् इति। शस् बहुअल्पर्थात् शस् बहुअल्पर्थात् शस् कारकात् अन्यतरस्याम् इति पदच्छेदः। बहु अल्पार्थात्, बहु अर्थात् अल्पार्थात्, बहु अर्थः अल्पार्थः। शस् कारकाभिधायी बहु अनन्तरम् अल्प, तदेव कारकात् इति उक्तं। कारकात् इति तत्र उक्तं। बहु तथा अल्पार्थक बहु अल्पार्थाच्च कारकाभिधायिनः शब्दाद् स्वार्थे शस् प्रत्ययः वा स्यात् इति सूत्रार्थः। तत्र पश्यतु, बहु अल्पार्थात् च कारकाभिधायिनः शब्दाद् स्वार्थे, तत्र स्वार्थे शस् प्रत्ययः भवति इत्यर्थः। यदा कारकाभिधायी भवेत् तत्र एवमस्ति। यदा उदाहरणं पश्यतु, उदाहरणं स्पष्टं भवति। बहूनि ददाति, पश्यतु तत्र बहूनि ददाति। बहूनि ददाति इत्यत्र बहु इति तत्र शब्दः अस्ति, सः कारकाभिधायी अस्ति, कारणं तस्य क्रियायोगः अस्ति। क्रियायोगः अस्ति इति कृत्वा तत्र कर्मत्वम् अस्ति। बहूनि ददाति, अल्पानि ददाति, अल्पं ददाति इत्यादि प्रयोगेषु कारकत्वम् अस्ति। तर्हि तादृश अर्थे तादृशाभिधेये कारकाभिधेयः अपि भवति, तत्र कारकाभिधायी अपि भवति, बहु अथवा अल्पार्थकमपि तत्र भवति। तादृश शब्देभ्यः किं भवति? ततः शस् प्रत्ययः भवति। बहु अल्प, बहु अल्प। तत्र पश्यतु, तत्र बहु बहु इति शब्दः मूलशब्दः बहु बहु इति शब्दात् शस् प्रत्ययः भवति। बहुशस् अव्ययः अस्ति बहुशः, तेन कारणेन विभक्तिलोपः भवति। शस् इत्यस्य सकारस्य रुत्वे विसर्गे बहुशः इति रूपं भवति। तर्हि बहूनि ददाति इत्यर्थे बहुशः ददाति इति प्रयोगः। बहुशः ददाति इति प्रयोगः भवति। एवमेवम् अल्पं ददाति इत्यर्थे अल्पशब्दाद् शस् प्रत्यये अल्प शस् सकारस्य विसर्गे अल्पशः इति रूपम्। अल्पशः इति भवति। बहु अल्पार्थात् मङ्गलामङ्गलवचनम् इति तत्र एकं वार्तिकमस्ति। तत्र बहु अल्पार्थात् मङ्गलामङ्गलवचनम् इति अस्ति। मङ्गलं कल्याणम्, अमङ्गलम् अकल्याणम्। तत्र वदति सः, यत् सर्वत्र न भवति इति नियमनं करोति। यत्र अधिक अनन्तरम् अल्पार्थशब्दः क्रमशः अधिक इति कल्याणार्थे, अल्प इति अकल्याणार्थे यत्र भवति, तत्रैव वस्तुतः किं भवति? यत् शस् प्रत्ययः भवति इति। यदा यदा कल्याण अकल्याणार्थे मङ्गल अमङ्गलं, बहु अल्पार्थात् मङ्गलामङ्गलवचनं। यत्र मङ्गलं नास्ति तत्र यदा ददाति तर्हि तादृश स्थानेषु शस् प्रत्ययः न भवति।
यदा उदाहरणं पश्यतु, बहूनि ददाति अनिष्टेषु, बहूनि ददाति अनिष्टेषु, तत्र मङ्गलत्वं नास्ति, अमङ्गलमस्ति। तत्र मङ्गलमस्ति चेत् शस् प्रत्ययः भवति, मङ्गलं नास्ति चेत् कल्याण अर्थः अभिधेयः अस्ति, तत्र अनिष्टेषु ददाति, अनिष्टेषु ददाति इति कल्याणं नास्ति। तेन कारणेन तत्र बहूनि इत्येव भवति, बहुशः इति न भवति। अभ्युदयेषु बहुशः भवति, अल्पं ददाति अभ्युदयिकेषु, अल्पं ददाति अभ्युदयिकेषु। यदा यदा उत्तमकाले न्यूनं ददाति तदेव कल्याणसमये न्यूनं ददाति इत्यर्थे तत्र अल्पमिति, तत्र अल्पशः इति न भवति, कारणं तत् विपरीतमस्ति, विपरीतमस्ति। अनिष्टेषु यत्र अमङ्गलं भवति तत्र अधिकं न देयं, यत्र मङ्गलं भवति तत्र देयम् इति अस्ति। अभ्युदयः श्रेयः, तत्र पश्यतु, बहूनि ददाति अनिष्टेषु इति, अर्थात् अनिष्टमस्ति, मम दातुम् इच्छा नास्ति, कदाचित् मम मां भीषयित्वा भाययित्वा स्वीकरोति, तर्हि तत्र अनिष्टमस्ति, तत्र मङ्गलं नास्ति, कल्याणं नास्ति। तर्हि तादृशसन्दर्भे यदा ददाति, बलेन ददाति, यदा कश्चन चोरः आगतः, चोरः आगत्य सम्पूर्णं चौर्यं करोति, चोरस्य भयात् सर्वं ददाति, तर्हि तद् मङ्गलमस्ति वा? नास्ति, कल्याणं नास्ति। तर्हि तत्र बहुशः ददाति इति प्रयोगः नास्ति, बहूनि ददाति इत्येव वक्तव्यं। तत्रार्थम् अर्थस्य नियमनं करोति तत्र। अनन्तरम् अभ्युदयः नाम श्रेयः, तत्र तादृशस्थानेषु अधिकं देयमस्ति, तत्र न ददाति। अभ्युदयिकेषु बहुदानम्, अनिष्टेषु अल्पदानं च मङ्गलम् इति मनोरमायां दत्तमस्ति। अभ्युदयिकेषु बहुदानं करणीयम्, अनिष्टेषु अल्पदानं च मङ्गलम्। तद्विपरीतदानं तु अल्प। एतत् सर्वं भवन्तः पश्यन्तु, एतत् सर्वम् अत्र विषयः। अभ्युदयिकेषु बहुदानम्, अनिष्टेषु अल्पदानं च मङ्गलं, तद्विपरीतदानं तु अमङ्गलम् इति भावः। अर्थग्रहणात्, अर्थग्रहणादि सूत्रे बहु अल्पार्थ इति अस्ति, बहु अल्पार्थ इति अस्ति। बहु अल्पार्थ इति ग्रहणेन तत्र किं करणीयमस्ति, तस्मिन् अर्थे वर्तमान अन्ये शब्दाः भवन्ति, तेषामपि विषये एवमेव भवति इति। तत्र उदाहरणाय भूरिशः, बहुशः इत्यर्थे भूरिशः इति प्रयोगः, अल्प इत्यर्थे स्तोकशः इति प्रयोगः, स्तोकः अल्पः, भूरि बहु, तर्हि तादृशार्थवाचकेभ्यः अपि शस् प्रत्ययः भवति इत्यर्थः। संख्यैकवचनाच्च वीप्सायाम् इति अग्रिमं सूत्रम्। संख्यैकवचनाच्च वीप्सायाम्, संख्यैकवचनात् च वीप्सायाम् इति त्रिपदं सूत्रम्। संख्यैकवचनात् च वीप्सायाम् इति त्रिपदं सूत्रम्। शस् इति अनुवर्तते, शस् इति अनुवर्तते। शस् इति अनुवर्तते। तत्र अन्यतरस्याम् इति अनुवर्तते, तद्धिताः ज्ञाप्रातिपदिकादि इत्यादिकम्। संख्यावाची प्रातिपदिकात् संख्या च एकवचनं च इति समाहारद्वन्द्वात् पंचमी संख्यैकवचनात् इति। तत्र मनोरमा संख्या च
एकवचनं च इति समाहारद्वन्द्वात् पंचमी एकत्वविशिष्टः अर्थः उच्यते अनेन इति एकवचनः। एकवचनस्य अर्थः अस्ति एकत्वविशिष्टः अर्थः उच्यते अनेन इति एकवचनः। तर्हि एकत्वविशिष्टार्थस्य वचन इति भावः विग्रहः। सूत्रार्थं पश्यामः। तत्र संख्यावाचकात् तदन्यस्मात् च एकत्वविशिष्टवाचकात् कारकाभिधायिनः प्रातिपदिकात् वीप्सायाः शस् वा इत्यर्थः। तत्र किं किं भवति? एकत्ववाचिनः इति एकत्वविशिष्टवाचकात् इति संख्यावाचकात् तद् अन्यस्मात् च एकत्वविशिष्टवाचकात् तत्र प्रातिपदिकात् किं भवति? वीप्सायां शस् वा स्यात् इत्यर्थः। वीप्सार्थे तत्र यदा यदा वीप्सां दर्शयति वीप्सार्थे भवति। यदा यदा उदाहरणं द्वौ द्वौ ददाति, दो दो देता है, तर्हि तस्मिन् अर्थे द्विषः ददाति इति प्रयोगः भवति। द्विषः इति वीप्सां दर्शयति तत्र शस्। द्वौ द्वौ ददाति संख्यावाची प्रातिपदिकात् तदा एकार्थाभिधायी एकवचनमिति विषयः नास्ति, एकार्थाभिधायी तत्र प्रातिपदिकात् वीप्सा यत्र द्योतिता भवति, वीप्सा यत्र द्योतिता भवति ततः शस् प्रत्ययः भवति इति। यथा एकत्वविशिष्ट तत्र संख्यावाचकात् तदन्यस्मात् च एकत्वविशिष्टवाचकात् कारकात् विधायिनः प्रातिपदिकात् वीप्सा। उदाहरणं संख्यावाची इत्यस्य उदाहरणमस्ति एतत्। द्वौ द्वौ ददाति, द्वौ द्वौ ददाति इत्यर्थे द्वि इति शब्दात् शस् प्रत्ययः भूत्वा द्विषः इति रूपं भवति। वीप्सार्थः भवति द्वौ द्वौ इति द्वित्वं भवति। पुनः द्विषः इति तत्र तस्मिन्नेव अर्थे पुनः शस् प्रत्ययः भवति चेत् पुनः द्विवारं द्वि द्वि इत्यस्य आवश्यकता नास्ति, उक्तार्थानाम् अप्रयोगः। यदा एकत्वविशिष्टस्य तत्र उदाहरणं वदति, माषं माषं ददाति, एकैक माषः इत्यर्थे माषं माषं ददाति इति माषशः इति प्रयोगः भवति। इति माषशः तत्र एकत्वविशिष्टार्थे तस्य उदाहरणम् एकवचनम् इति तत्र उक्तम्। एकत्वविशिष्टार्थस्य एकैकं ददाति इत्यर्थः। एकैकं माषं माषं ददाति इत्यर्थे एक माषशस् माषशः इति प्रयोगः भवति। तदनन्तरं पुनः किमस्ति? प्रस्थशः। प्रस्थशः एक प्रस्थ तदपि एक परिमाणत्वमस्ति। प्रस्थं प्रस्थं ददाति इति प्रस्थशः। तत्र एवमस्ति, संख्यैकवचनादिति अस्ति। तत्र किमस्ति? तत्र किं संख्यैकवचनादित्यत्र व्यक्तिशः अस्ति। तत्र व्यक्तिशः अस्ति इति कृत्वा यत्र जात्यर्थः भवति तत्र न भवति। तदेव तत्र उक्तं संख्यैकवचनात् किम् इति प्रश्नः। संख्यैकवचनात् इति तत्र एकत्वार्थाभिधायी तत्र वदति, इत्युक्ते तत्र वैयक्तिकं भवति, व्यक्तिशः भवति। तत्र पश्यतु, तेन कारणेन यत्र जात्यर्थत्वं भवति तन्न भवति। घटं घटं ददाति इति भवति, तत्र घटशः ददाति इति प्रयोगः न भवति। किमर्थं? तत्र घटम् इति जाति अस्ति, जाति अस्ति, तेन कारणेन तत्र शस् प्रत्ययः न भवति।
अनन्तरं पुनः वीप्सायाम् इति अस्ति, तस्य प्रत्युदाहरणमस्ति किमस्ति, द्वौ ददाति। यत्र वीप्सा अस्ति तत्रैव एषः प्रयोगः भवति। यदा केवलम् एकवारमेव अस्ति द्वौ ददाति इत्यत्र द्विषः ददाति इति प्रयोगः न भवति। वीप्सार्थः यत्र भवति तत्रैव भवति, वारं वारं करोति तत्रैव भवति, द्वौ द्वौ ददाति। कारकादित्युक्तं, कारकत्वं यत्र भवति, ददाति इति क्रियापदम् अस्ति इति कृत्वा तत्र कारकत्वम् अस्ति। यत्र द्वयोः स्वामी इत्यत्र कारकत्वं नास्ति, षष्ठी अस्ति, षष्ठी अस्ति तत्र कारकाभिधायत्वं नास्ति, कारक अभिधानं नास्ति इति कृत्वा द्वयोः इति शब्दात् षस् न भवति। कारणं द्वयोः स्वामी इत्यत्र षष्ठी अस्ति, कारकविभक्ति नास्ति, तत्र कारकत्वं नास्ति, कारकत्वं नास्ति इति कृत्वा तत्र किं न भवति, अनेन सूत्रेण शस् प्रत्ययः न भवति। तर्हि एवं दलप्रयोजनं दर्शितं तत्र पञ्चसङ्ख्यैकवचनात् वीप्सायां कारकात् इति एवं त्रयाणामपि शब्दानां तत्र प्रयोजनं दर्शितम् इति तस्य विषयः। प्रतियोगे पञ्चम्यास्तसिः, प्रतियोगे प्रति इति शब्दस्य योगे, प्रतियोगे प्रतिना कर्मप्रवचनीयमस्ति, प्रति प्रतिशब्दस्य किमस्ति, प्रतिशब्दस्य कर्मप्रवचनीयसंज्ञा अस्ति, प्रति प्रतिनिधि प्रतिदानयोः इति अस्ति। तत्र किमस्ति, प्रतियोगे पञ्चम्याः तसिः इति त्रिपदं सूत्रम्, प्रतियोगे पञ्चम्याः तसिः इति अन्यतरस्याम् इति अनुवर्तते। तसि प्रत्यय विधायकं सूत्रम्, अर्थात् प्रतिशब्दस्य योगे, प्रति इति कर्मप्रवचनीयेन योगे या पञ्चमी विहिता तदन्तात् तसिः प्रत्ययः स्यात्। प्रतिशब्दः, प्रतिशब्दस्य योगे पञ्चमी विभक्ति भवति, वयं जानीमः तत्। कारणं तत्र प्रतिनिधि प्रतिदाने च यस्मात् इति तत्र पञ्चमी विभक्ति तु उक्तमस्ति प्रतिशब्दस्य कर्मप्रवचनीयेन योगे। यदा तत्र वयं जानीमः तत्र प्रद्युम्नः कृष्णात् प्रति इति प्रयोगः अस्ति, प्रद्युम्नः कृष्णात् प्रतिः इति अस्ति। तत्र प्रतिशब्दयोगेन कृष्णात् इति पञ्चमी अस्ति, प्रति इति कर्मप्रवचनीयम्, अर्थात् प्रद्युम्नः कृष्णस्य प्रतिनिधिः अस्ति इत्यर्थे। तत्र तस्मिन् अर्थे तत्र कृष्णात् इति पञ्चमी अस्ति। कस्मात् पञ्चमी? तत्र प्रतिशब्दस्य योगेन, प्रतियोगः प्रतिशब्दस्य योगेन, प्रति इति कर्मप्रवचनीय योगेन तत्र पञ्चमी विहिता अस्ति कृष्णशब्दात्। तर्हि यस्मात् पञ्चमी विहिता, कस्मात् पञ्चमी विहिता? कृष्णशब्दात् पञ्चमी विहिता। तर्हि तस्मात् किं भवति, तस्य स्थाने तसिः स्यात्, तसि प्रत्ययः भवति इत्यर्थः। यः पञ्चम्यन्तशब्दः, यः पञ्चमी विभक्ति प्रत्ययः यः, सः यस्मात् शब्दात् विहितः तस्मात् शब्दात् तसि प्रत्ययः भवति इत्यर्थः। अत्र उदाहरणे एवमस्ति, प्रद्युम्नः कृष्णतः प्रति, प्रद्युम्नः कृष्णतः प्रति, प्रद्युम्नः कृष्णात् प्रति इति अस्ति मूलतः, कृष्णात् प्रति इति पञ्चमी अस्ति। तस्य नियमः एवं प्रति इति शब्दः तत्र प्रतिः प्रतिनिधि प्रतिदानयोः इति सूत्रेण तत्र तस्य कर्मप्रवचनीयसंज्ञा, कर्मप्रवचनीयसंज्ञा यत्र भवति तत्र तस्य योगे प्रतिनिधि प्रतिदाने च यस्मादिति तत्र पञ्चमी विभक्ति, तस्य पञ्चमी विभक्तेः स्थाने किं भवति, तस्य प्रत्ययः भवति। तर्हि कृष्ण तस्, कृष्ण तस् सकारस्य रुत्वे विसर्गे कृष्णतः इति प्रयोगः भवति, कृष्णतः इति। अयं नियमः केवलं
तत्रैव न भवति आद्यादिभ्यः उपसंज्ञानम् इति अपि उक्तम्। आद्यादि कश्चन गणः अस्ति, आद्यादिगणः अस्ति, तेभ्यः यदा आदि मध्य अन्त पृष्ठ पार्श्व एते शब्दाः तत्र आद्यादिभ्यः इति गणे भवति। आद्य मध्य अन्त पृष्ठ पार्श्व एते शब्दाः भवन्ति। तर्हि एतेभ्यः शब्देभ्यः अपि तस्य प्रत्ययः भवति। एतेभ्यः शब्देभ्यः अपि तस्य प्रत्ययः भवति। आद्यादि आदितः आदौ इत्यर्थे आदितः इति प्रयोगः, मध्यादित्यर्थे मध्याद् वा मध्ये वा इत्यर्थे मध्यतः सभी विभक्त्यर्थेषु भवति तत्। एवं पञ्चमी इति नास्ति, सर्वविभक्त्यर्थेषु भवति। पार्श्वादित्यर्थे पार्श्वतः, पृष्ठादित्यर्थे पृष्ठतः, अन्ते सप्तमी पश्यतु, अन्ते इत्यर्थे अन्ततः इत्यादि प्रयोगाः भवन्ति। पश्यतु, आदितः, आदौ आदितः, मध्यतः, अन्ततः, पृष्ठतः, पार्श्वतः। आकृतिगणोऽयम् अस्मिन् गणे भवति इति स्वरेण इत्यर्थे स्वरतः, वर्णेन इत्यर्थे वर्णतः। स्वरतो वर्णतो वा इति महाभाष्ये तत्र वयं पठितवन्तः इति अस्ति। अस्तु, तर्हि तत्र